श्रीमद् रामायणे सुन्दरकाण्डे षट्चत्वारिंशः सर्गः। हतान् मन्त्रिसुतान् बुद्ध्वा वानरेण महात्मना रावणः संवृताकारः चकार मतिमुत्तमां सविरूपाक्षयूपाक्षौ दुर्धरं चैव राक्षसं प्रगसं भासकर्णं च पञ्चसेनाग्रनायकान् सन्धिदेशदशग्रीवो वीरानयविशारदान् हनुमद्ग्रहणे व्यग्रान् वायुवेगसमान्युधि यातसेनाग्रगाः सर्वे महाबलपरिग्रहाः स वाजिरथमातङ्गाः स कपिशास्यताम् इति यत्तैश्च खलु भाव्यं स्यात् तमासाद्यवनालयं कर्म चापि समाधेयं देशकालविरोधितं न ह्यहं तं कपिं मन्ये कर्मणा प्रतितर्कयन् सर्वथा तन्महद्भूतं महाबलपरिग्रहं भवेदिन्द्रेण वा सृष्टम् अस्मदर्थं तपोबलात् स नागयक्षगन्धर्वाः देवासुरमहर्षयः युष्माभिः सहितैः सर्वैः मया सह विनिर्जिताः तैरवश्यं विधातव्यं व्यलीकं किञ्चिदेव नः तदेव नात्र सन्देहः प्रसह्य परिगृह्यता नावमान्यच्च युष्माभिः हरिक्रूरपराक्रमः दृष्टा हि हरयः पूर्वं मया विपुलविक्रमाः वाली च सह सुग्रीवो जाम्बवां च महाबलः नीलसेनापतिश्चैव ये चान्ये द्विविधातयः नैवं तेषां गतिर्भीमा न तेजो न पराक्रमः न मतिर्न बलोत्साहो न रूपपरिकल्पनं महत्सत्त्वम् इदं ज्ञेयं कपिरूपं व्यवस्थितं प्रयत्नं महतास्ताय क्रियताम् अस्य निग्रहः कामं लोकास्त्रयस्येन्द्राः ससुरासुरमानवाः भवदामग्रदस्दातुं न पर्याप्तारणाजिरे तथापि तु न यज्ञेन जयमाकाङ्क्षतारणे आत्मारक्ष्यप्रयत्नेन युद्धसिद्धिर्हि चञ्चला ते स्वामिवचनं सर्वे प्रतिगृह्य महोजसः समुत्पेदुर्महावेगा हुताश समतेजसः रथैर्मत्तैश्च मातङ्गैः वाजिभिश्च महाजवैः शस्त्रैः च विविधैः तीक्ष्णैः सर्वैः चोपचिताबलैः ततस्तं ददृशुर्वीरा दीप्यमानं महाकपिं रश्मिमन्दं विवोत्यन्तं स्वतेजोरश्मिमालिनं तोरणस्थं महोत्साहं महावेगं महाबलं महामतिं महावीर्यं महाकायं महाभुजं तं समीक्ष्यैव ते सर्वे दिक्षु सर्वास्वस्थिताः तैस्तैः प्रहरणैर्भीमैः अभिपेदुस्ततस्ततः तस्य पञ्चायसास्तीक्ष्णाः श्रिता पीतमुखाशुराः शिरस्युद्बलपत्राभा दुर्धरेण निपातिताः सतैः पञ्जभिराविद्धः शरैः शिरसि वानरः उत्पपात नदन् व्योम्नि दिशो दश विनादयन् ततस्तु दुर्धरो वीरः सरदसद्यकार्मुकः किरन् शरशतैस्तीक्ष्णैः अभिपेदे महाबलः स कपिर्वारयामास तं व्योम्नि शरवर्षिणम्।
वृष्टिमन्तं पयोदान्ते पयोदम् इव मारुतः अद्यमानस्ततस्तेन दुर्धरेणानिलात्मजः चकारनिनदं भूयो व्यवर्धत च वेगवान् स दूरं सहसोत्पत्य दुर्धरस्य रते हरिः निपपात महावेगो विद्युद्राशिर्गिराविव ततः समतिताष्टाश्वं रतं भग्नाक्षकूबरं विहाय न्यपतद्भूमौ दुर्धरस्त्यक्तजीवितः तं विरूपाक्षयूपाक्षौ दृष्ट्वा निपतितं भुवि सञ्जातरोषौ दुर्धर्षौ उत्पपेदत्पुररिन्दमौ सताभ्यां सहसोत्पत्य विष्टितो विमलेम्बरे मुद्गराभ्यां महाबाहुः वक्षस्य विहतः कपिः तयोर्वेगवतोर्वेगं विनिहत्य महाबलः निपपात पुनर्भूमौ सुपर्णसमविक्रमः ससालवृक्षमासाद्य तमुत्पाट्य च वानरः तावुभौ राक्षसौ वीरौ जघान पवनात्मजः ततस्तां स्त्रीन् हता ज्ञात्वा वानरेण तरस्विना अभिपेदे महावेगः प्रसह्य प्रगसो हरिं भासकर्णश्च संक्रुद्धः शूलमादाय वीर्यवान् एकतः कपिशार्दूलं यशस्विनम् अवस्थितं पट्टसेन शिदाग्रेण प्रहस प्रत्यबोधयत् भासकर्णश्च शूलेन राक्षसः कपिसत्तमं सताभ्यां विशदैर्गात्रैः अस्रिग्दिक्ततनूरुहः अभवत् वानरक्रुद्धो बालसूर्यसमप्रभः समुत्पाट्य गिरिशृङ्गं स मृगव्यालपादपं जगान हनुमान् वीरो राक्षसौ कपिकुञ्जरः ततस्तेष्ववसन्नेषु सेनापतिषु पञ्चसु बलं तत् अवशेषं च नाशयामास वानरः अश्वैरश्वान् गजैर्नागान् योधैर्योधान् रथैरथान् स कपिर्नाशयामास सहस्राक्ष इवासुरान् हतैर्नागैस्तुरङ्गैश्च भग्नाक्षैः स महारथैः हतैश्च राक्षसैर्भूमि रुद्धमार्गासमन्ततः ततु कपिस्तान् त्वजिनीपदीन् रणे निहत्य वीरान् सबलान् सवाहनान् तदेव वीरः परिगृह्य तोरणं कृतक्षणकाल इव प्रजाक्षये इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे ४४ सर्गः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। आञ्जनेयमूर्ति की जय। सद्गुरुनाथ महाराज की जय।